महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्रद्वारा अर्चनम्। ॐ जटाटवीगलज्जल प्रवाहवावितस्थले गलेवलम्बलम्बितं भुजङ्गतुङ्गमालिकां टमट्टमट्टमट्टमन्निनाथमट्टमरमयं चकालचण्डताण्डवं तनोतु नः शिव। जटाकटाह सम्भ्रम भ्रमञ्जनं पनिर्झरे विलोलवीचिवल्लरी विराजमानमूर्धने धगद्धगद्धगज्ज्वल लाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रदक्षिणं मम धराधरेन्द्रनन्दने विलासबन्धुबन्धुना पुनर्दिगन्त सन्तति प्रमोदमान मानसे कृपाकटाक्षधोरणे निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुने जटाभुजङ्ग उत्तरीयमेतुरे मनो विनोदमद्भुतं विभक्तभूतभर्तरे सहस्रलोचन प्रभेत्रभेटलेखशेखर प्रमोदधूरि धोरणे विधूतराङ्गिपीठभो भुजङ्गराजमालयानि भद्रजाटजूट। महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्रद्वारा।